श्री गुरुभ्यो नमः। केंद्रीय संस्कृत विश्वविद्यालयतः केंद्रीय संस्कृत विश्वविद्यालयतः स्वातंत्र्य वीर स्मृति व्याख्यानमाला इति व्याख्यानसरणिः आयोजिता प्रचलति। शुभावसरे अस्मिन् भारतीय स्वातंत्र्य लाभार्थं ये संस्कृतज्ञाः स्वकवि परिश्रमैः योगदानिनः आसन् तान् तत्कृतिंश्च अधिकृत्य शैमुषी प्रपंचे अधिकृताः तत्र भवन्तः पंडिताः स्वविशिष्टं व्याख्यानं विधास्यन्ति। ಬಂದಿಲ್ಲ ಮುಖದರ್ಶನ ಮಾಡಿ ಸುಮ್ಮನೆ ಕೂತ್ಕೊಂಡು ಶುರುವಾಗಿದೆ ಈಗ ರೆಕಾರ್ಡಿಂಗ್ ಪ್ರೋಗ್ರೆಸ್ ಅಂತ ಬಂತು. श्री गुरुभ्यो नमः। केंद्रीय संस्कृत विश्वविद्यालयतः स्वातंत्र्य वीर स्मृति व्याख्यानमाला इति व्याख्यानसरणिः आयोजिता प्रचलति। अस्मिन् शुभावसरे भारतीय स्वातंत्र्य लाभार्थं ये संस्कृतज्ञाः स्वकवि परिश्रमैः योगदानिनः आसन् तान् तत्कृतींश्च अधिकृत्य शैमुषी प्रपंचे अधिकृताः तत्र भवन्तः विद्वांसः स्वं विशिष्टं व्याख्यानं विधास्यन्ति। तदद्य वासरे स्वातंत्र्य कवि धीर अन्यतमान् बुर्ली उपाह्वान् श्री श्रीनिवासाचार्यान् अधिकृत्य अस्मत् प्रार्थनानुसारेण व्याख्यातुमागताः विद्वान् श्री रामविठ्ठलाचार्याः इते आचार्याः पूर्णप्रज्ञ विद्यापीठे चिरं विद्यार्थीन् विविधेषु शास्त्रेषु कुशलम् अध्याप्य सम्प्रति न्याय विभागे सर्वकारीय प्राध्यापकाधिकारान् निवृत्ताः अथापि श्रुतिविहित अध्ययन अध्यापनादिषु सर्वदा नितरां सुवृत्ताः वर्तन्ते। लोकविश्रुतकीर्तयः इमे मे गुरवः परस्मात् परिचयपदं नार्हन्ति यथा दिनमणिः। अहमपि येषां शिष्यकोटिषु एकः कोटिः इति सहर्षं परिभाव्य तेभ्यः आचार्येभ्यः केंद्रीय विश्वविद्यालय पक्षतः पूर्णप्रज्ञ संशोधन मंदिर पक्षतश्च सभक्ति सप्रणामं सुस्वागतं विवक्षे। अथ अत्र अंतर्जाल परिषदि समेतेभ्यः श्रोतृभ्योऽपि सादरं
स्वागतं व्याहरामि। तदिदानीम् आचार्याः स्वभावसिद्ध काव्यालंकार रसिताभिः अक्षुण्णैः स्ववाग्जरीभिः नः अनुगृह्णन्तु इति सविनयं सम्प्रार्थयामि। मंगलम भगवान विष्णु मंगलम मधुसूदन मंगलम देवकी पुत्रो मंगलम गरुडध्वजः। प्रथमो हनुमान नाम द्वितीयो भीमयेव च पूर्णप्रज्ञस्तृतीयश्च भगवत् कार्य साधकः। पूर्ण प्रज्ञा संशोधन मंदिरतः स्वातंत्र्य वीर स्मृति मालिका मध्ये प्रथित यशसां गत वयसां श्री गुर्ली श्रीनिवासाचार्याणां विषये आचार्य ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಆಚಾರ್ಯ स्वातंत्र्य वीर कविपुंगवानां स्मरण माला कार्यक्रमे अस्मिन् अद्य अभिनव बाणभट्टः इति उपाधिभूषितानां श्री पंडित बुर्ली श्रीनिवासाचार्याणां विषये कांचित् वाचं व्याहर्तुम् अवकाशः लब्धः इति अहं मां धन्यं जानामि। बुर्ली श्रीनिवासाचार्याः सदाचार पांडित्य समन्वितानां बुर्ली श्री वासुदेवाचार्याणां पुत्रवराः श्री बुर्ली श्रीनिवासाचार्याः। प्रायः सर्वेपि अत्र सन्तः महान्तः विद्या विनयादि भूषिताः सत्कर्मानुष्ठान निरताः अपि विरेजुः। न्याय वेदांत शास्त्र विचक्षणाः गजेन्द्रगढ़ बालाचार्याः सतार ग्रामीयाः एतं तेजस्विनं मनस्विनं श्रीनिवासाचार्यं वामनाकारं समवलोक्य स्वीय कला समर्पणाय अयं पात्रभूतः इत्यवधार्य सर्वविद्याः अस्मै उपदिदिशुः। अनन्तरं श्रीमदुत्तरादिमठाधीशानां पीठाधिपतीनां अनेकेषां पीठाधिपतीनामपि शास्त्रपाठकानां वैराग्य औदार्यादि गुणगण मंडितानां श्रीमत् सत्यध्यान तीर्थ स्वामी पादानां समीपे वेदान्तमधिगत्य गार्हस्थ्य धर्मम् अन्वतिष्ठन् श्रीनिवासाचार्याः। एतेषां जन्मभूमिः बागिलकोटे ग्रामः। तत्र प्रतिवत्सरम् आश्विन मासे ज्ञान संस्कृति प्रसाराय विद्वद्गोष्ठीम् आयोजितवन्तः। तत्र दिगंत विश्रांत कीर्तयः पूज्याः पंडित मळगी वेदव्यासाचार्याः गलगली कूर्माचार्याः गलगली रामाचार्याः नागसंपिगे कृष्णाचार्याः प्रभृतयः अनेके विद्वांसः समुपस्थिताः स्वीय पांडित्य प्रतिभापूर्ण प्रवचनादिभिः पंडित पामरान् आरंचितवन्तः। 2030 क्रैस्तवर्षे अमी महान्तः बागिलकोट ग्रामं परित्यज्य बेळगावी ग्रामे उषित्वा पंडित गलगले रामाचार्याणाम् अविस्मरणीय सहकारेण मधुरवाणी नाम्नीं संस्कृत पत्रिकां संस्कृत संस्कृति प्रचाराय समारभन्त। इयं पत्रिका पंडित वरेण्यानां प्रौढ़ विद्यार्थिनां च लेखनैः गुम्फिता प्रतिभाभासक
समस्यापूर्ति श्लोकैः अप्रकटित अपूर्व ग्रंथगत प्रमेय प्रकाशनैश्च अशोभत। अपि च समाजगत विविध विकृति संज्ञापन मुखेन जीवन आदर्शं जीवन मौल्यं विज्ञापयन्ति सरल सुंदर शैल्या मंदजन मनोहारिणी प्राज्ञजन मनोरंजनी च भूत्वा आसेतोः आ हिमालयात् रेजे। एवमेव संस्कृत भाषया व्यवहर्तुकामानाम् आबालवृद्धानाम् उपकृतये गीर्वाण वाग्वर्धिनी सभा इति एकां सभां निर्माय बेळगाव पुणे गदग इत्यादि नगरेषु संस्कृत भाषा जिज्ञासूनां भाषां बोधितवन्तः श्रीनिवासाचार्याः केवलं संस्कृत भाषा प्रेमणा एव। एतेषां प्रोत्साहकाः एतेषु विद्वज्जन दुर्लभ गुणग्रहण दक्षतां संस्कृत संस्कृति समुज्जीवन दीक्षां तंत्रांतर प्रवर्तकाचार्य परंपरादिषु विद्यमान पूज्यता प्रकर्षादिकंच विज्ञाय सौहार्दातिशयेन स्वात्मानमेव समर्प्य धन्यं मन्याः बहवः अभूवन् विद्वन्मान्याः। तेषु च एते प्रथिताः सन्ति श्रीमती क्षमादेवी NC केलकर, प्रोफेसर KN वाटवे, पुरुषोत्तम शास्त्री रानडे, गणेश शास्त्री सिंधे, PV काणे प्रभृतयः। एते सर्वेपि तदानीन्तन प्रसिद्धाः संस्कृत विद्वांसः संस्कृत प्रोत्साहकाः। सुप्रसिद्धाः न्यायाधीशाः NS लोकूर बावडेकर प्रभृतयः सर्वदापि मार्गदर्शकाः प्रोत्साहकाः पोषकाश्च आसन् श्रीनिवासाचार्याणां संस्कृत प्रचार कार्येषु। एवमेव एतेषाम् अपूर्व गुणैः आकर्षिताः मेधावी मूर्धन्याः BN दातार, KM मुंशी, PM लोड, CD देशमुख प्रभृतयः तदीय संस्कृत प्रसार कार्यं समुचित सत्कारादिना समभ्यनन्दन्त। तत्र श्रीनिवासाचार्याणां कर्तृत्व शक्तिं सरल सुंदर गद्य पद्य निर्माण चातुरीं समवलोक्य दर्भांग विश्वविद्यालय विद्वत् परिषत् एतेषाम् अभिनव बाणभट्टः इति अन्वर्थ उपाधि प्रदानेन स्वस्य महत्तां विद्वत् प्रियतांच दिगंत विश्रान्तमकरोत् इति सुप्रथितम्। तथैव 47-19 क्रैस्तवर्षे मेलुकोटे ग्रामे प्रवर्तित अखिल भारत संस्कृत साहित्य विद्वत् सदसि सर्व अविवादम् अध्यक्ष पदवी प्रदानेन सर्वे विद्वांसः श्री बुर्ली श्रीनिवासाचार्येषु आदरातिशयं प्रकटितवन्तः इति वार्ता एव श्रवण मनोहारिणी इति ज्ञायते। अनन्तरम् एते 12 वत्सर पर्यन्तं मधुरवाण्याः संपादन कर्मणि व्यापृताः। हृद्य गद्य निर्पद्य निर्माण चतुराः श्री गलगली रामाचार्याः बुर्ली श्रीनिवासाचार्याणां गुणगणाकर्षितां तदीयां कीर्तिं तेषां मरण समये मधुरवाण्यां लेखनेन प्रास्तावयन्। एते तु एतादृशाः स्वातंत्र्य पूर्वकालीनाः बुर्ली श्रीनिवासाचार्याणां विशेषतः व्यक्तित्व परिचयः। तेषां गीर्वाण तेषां मधुरवाणी पत्रिकातः कानिचन लेखनानि अत्र समुद्धृत्य तेषां वाक्य सौंदर्यं भाव माधुर्यम् अस्माभिः अनुभूतुं शक्यते। गीर्वाणवाणीम् अधिकृत्य एकत्र तैः तस्मिन् काले प्रवचनं कृतं। तस्यापि प्रवचनस्य सारांशः मधुरवाण्याम् उट्टङ्कितः। तत्र एवं वर्तते, तेषामेव वाक्यानि अहम् उदाहरामि।
यदि इयं भाषा जगति बह्वीनां भाषाणां जनयित्री अनेकासां भाषाणां परमोपकारिणी उपेक्षते तर्हि महती हानिः सम्पत्स्यते इत्यवगच्छन्तु तत्र भवन्तः। यतः एतस्याः गीर्वाणवाण्याः उपेक्षाकरणेन स्वस्व मातृभाषास्वपि पाण्डित्यम् अनधिगच्छन्तः क्लिश्यन्तेव जनाः इति नैव विस्मर्तव्यं सर्वथा। तदानीमपि एतत् कालमिव तदानीमपि संस्कृतविरोधिनः केचन आसन् इति अनया वाक्यसरण्या ज्ञायते। तेषां कृते ते उद्बोधितवन्तः यदि संस्कृतभाषायाः हानिः भवेत् अथवा संस्कृतभाषायाः उपेक्षा भवेत् तर्हि संस्कृतभाषया पोषितात्मा स्वस्व मातृभाषाः याः सन्ति तत्रापि पाण्डित्यं न लभते इति ते उद्बोधयन्ति। तदानीमपि हिंदी भाषा एव राष्ट्रभाषा इति यः विवादः इदानीमपि वर्तते तदानीपि सः विवादः उद्धृतः। तत्कृते एते वर्णयन्ति हिंदी भाषायाः प्रसाराधिक्येन मितो व्यवहारे सौकर्यं भवति इति मन्यन्ते बहवः। परमयं प्रयत्नः उत्तरभारते स्यात् सकले सफलः किन्तु दक्षिणदेशे न फलाय कल्पते इति बाढं वयम् आचक्ष्महे। यतः कर्णाट आंध्र चोल केरल भाषाणां हिंदी सादृश्य लेश अस्पृष्टतया तद्देशवासिनां हिंदी भाषा प्रयत्न विशेषमन्तरा न स्वायत्ता भवति। यदि प्रयत्न विशेषाश्रयणमेव अवश्यं कर्तव्यं भवति तर्हि किमपराधं भगवत्या गीर्वाणवाण्या इति पृच्छन्ति। यदि हिंदी भाषा सादृश्य रहित दक्षिण भारतीयाः हिंदी भाषां प्रयत्नपूर्वकं यदि अध्येतव्या भवति तमेव प्रयत्नं संस्कृतवाण्यामेव कुर्वन्तु इति ते प्रतिपादयन्ति। केचन अज्ञात संस्कृत साहित्यरसाः पंडितं मन्याः संस्कृत शब्द श्रवणमात्रेणैव नितरां जुगुप्साम् आवहन्तः सूर्यकिरण भीताः दिवान्धा इव मृतभाषा इत्यपशब्दैः दूषयन्तः दूरतः पलायमानाः मृतकल्पताम् आत्मनः प्रख्यापयन्ति। संस्कृत भाषा मृतभाषा इति वाग्धोरणी तदानीं काले आसीत्। अस्मिन्नपि काले केचन मूर्खाः वदन्ति एव। तत्र एवं ते वदन्ति केचन अज्ञात संस्कृत साहित्य रसाः पंडितं मन्याः संस्कृत शब्द श्रवणमात्रेणैव नितरां जुगुप्साम् आवहन्तः सूर्यकिरण भीताः दिवान्धा इव मृतभाषा इति अपशब्दैः दूषयन्तः दूरतः पलायमानाः मृतकल्पताम् आत्मनः प्रख्यापयन्ति। मृत भाषा नैव मृता संस्कृत भाषा मृत भाषा ये वदन्ति ते एव स्वयं मृतकल्पाः इति एते प्रतिपादयन्ति। प्रायो जगति विद्यमानानां सर्वासामपि भाषाणाम् अमृतत्वप्रदायिनी स्वयं अमृत रस अमोघ अगाध प्रवाह परंपरायाः जनयित्री सरसा सरला सुरभारती कथं स्यान्मृता इत्यपि नावगच्छन्ति मूढधियाः। सर्वासां भाषाणाम् अमृतत्वप्रदायिनी एषा सुरभाषा कथं स्वयं मृता भवति इति ते आक्षिपन्ति। यदि स्यादियं मृता तर्हि जगति विद्यमानाः प्रायः सर्वाः अपि भाषाः मृता स्युः इत्यवगच्छन्तु ते। यदि संस्कृत भाषा मृता तर्हि सर्वाः अपि भाषाः मृतप्रायाः भवन्ति इति जागरन्ति। जगतो महाप्रलयेपि चतुर्दशसु लोकेषु प्रलयो ददौ मज्जितेष्वपि संस्कृतेयं भाषा सनातनी नित्या न नाशमधिगच्छति इति संस्कृत भाषायाः अस्याः विजय विशेषम् अवगत्य परहर्ष गिरिशिखरस्य परां कोटिम् अध्यारोहन्तु तत्प्रणयिनः इति बाढम् आश्वासयामो वयम्। एतद्वचः अतिसुन्दरं। महाप्रलयेपि चतुर्दशसु लोकेषु प्रलयो ददौ मज्जितेष्वपि भगवतः बुद्धौ संस्कृत भाषा सनातने नित्या न नाशमधिगच्छति इति श्रुतिभिः वर्ण्यते।
तादृश संस्कृतभाषायाः अस्याः विजयविशेषम् अवगत्य परहर्ष गिरिशिखरस्य परां कोटिम् अध्यारोहन्तु तत्प्रणयिनः इति बाढम् आश्वासयामो वयम् इति ते श्रीनिवासाचार्याः गीर्वाणवाणी व्यवहारोपयोगिनी इति लेखने वर्णयन्ति। अन्तिमे अतः गीर्वाणवाणी भगवती सर्वोपकारिणी सर्वोपयोगिनी सरला सरसा च इत्यवगम्य तां विशेषतः प्रचार्य राष्ट्रभाषात्वेन तामेव उपयोक्तुं प्रयतन्तां सर्वे इति सविनयं सबहुमानं सानन्दं सम्प्रार्थ्य घंटावादनभिया विरमामो वयम् इत्यलं पल्लवितेन इति द्वितीय संस्कृत साहित्य सम्मेलने आचार्यैः कृतः अयम् उपन्यासः अस्यां मधुरवाण्यां प्रकाशितः। तत्र आरम्भे ते वर्णयन्ति स्वयं पुरा किल भिन्न भिन्न भाषाणां भिन्न भिन्न विषय निवासिनां समागमे मिथः व्यवहार प्रसंगे इयमेव दिव्यावाणी प्रागपि समादृता अधुनापि आद्रियते पुरस्तादप्यादृता भविष्यत्येव इति घंटाघोषं ते वर्णयन्ति। अतः सर्वस्मिन्नपि काले संस्कृत संस्कृति विरोधिनः स्वयं ज्ञानी स्वयं पंडितं मन्याः दिवान्धाः वर्तन्ते एव। तस्मिन् काले एतादृशाः विद्वांसः संस्कृत भाषायाः प्राबल्यं तस्य समुन्नतिं च प्रतिपादयन्ति स्म। इदानीमपि एते तादृशाः जनाः अपि सन्ति ये एवं संस्कृत साहित्यस्य प्रौढतां प्रतिपादयन्तः विद्वांसः अपि सन्ति। अनन्तरं शीलदेवते इति एकः लेखः अस्ति। तदापि ते तु हे शीलदेवते अनाथासि इति प्रायः एतस्मिन् समये यदि आचार्याः स्युः ते व्यथितमनसः भवेयुः तदानीमेव स्त्रीणां रंगवेदिकासु स्वसौन्दर्य प्रकटनादिकम् अवगत्य विषादेन एतत् लेखनं तैः लिखितमस्ति। तत्र तान्येव वाक्यानि अहम् अनुवदामि। नृत्यन्ति गायन्ति नटन्ति कामं कन्याः कुलीनाः बत रंगभूमौ प्रोत्साहकास्तत्र हि राष्ट्रधुर्याः तस्यानुमन्ता जरठो महात्मा इति विषादेन शोकः एव श्लोकत्वेन प्रकटितः आरम्भे। उपक्रमे शीलस्य महत्तां ते प्रतिपादयन्ति। शीलं हि संस्कृतिस्थैर्यमूलं निःश्रेयस प्रासाद सोपानभूतम् अभ्युदय पादप अंकुरं स्वाभिमान जीवझरी प्रभवं परकीय आक्रमण प्रवाह निरोध क्षमं प्रताप ज्योति प्रसवी तीव्रतर अधिज्वाला शमनं प्रतिभा प्रभाकरं नवस्फूर्ति प्रदायी दिव्य तेज प्रसारी शारद सुधाकर रसोदर यशो विसर विस्तारी मन प्रसादकम आत्म प्रत्ययजनकम परेशां विश्वास उत्पादकम संपत् संपादकम विपन् निवारकम देवतानुग्रह निदानंच इति ते शीलस्य महत्तां वर्णयन्ति। तत्र इतिहासे काश्चन कथाः समुद्धृत्य शीलस्य महिमानं वर्णयन्ति। यदवलम्ब्यैव पुराणपुरुषः श्रीरामः विपदा अभिभूतोऽपि राजपद भ्रंशितोऽपि वनवास दुःखितोऽपि रक्षसा अपहृतदारोऽपि पुनस्ततार विपत्ति पारावारम् अवाप समृद्धं विपुलं राज्यम् अनुबभूव सुख परंपरां मुमुदे च गुणोदारैः दारैः यम अवमत्य धनदानुजोऽपि बलात् समालिंगित त्रैलोक्य राज्य लक्ष्मीकोऽपि निरूपम ऐश्वर्य समृद्धोऽपि प्रसन्नीकृत परमेश्वरोऽपि
समासादित दुर्लभतम विपुल वरोपि महाशैल कैलास उत्पाटने समुद्दंड विंशति भुज दंडोपि विश्व विद्रावणः रावणः क्षणादेव क्षोणीतल रुचिमास्वादत् कोश निर्यत् रुधिराक्त कराल करवाल तुलित रसनैः दशभिः वदनैः मूर्तिमता शीलेन इव रामेण निशिततर शराहतः। केवलं रामः स्वगत शील बलेनैव दुष्टः रावणः मारितः देश राष्ट्र रक्षणञ्च कृतम् इति वर्णयन्ति। अनन्तरं तत्र यमेव आश्रित्य जगदाह्लादकोऽपि जगदाह्लादकः बालोऽपि प्रह्लादः समुल्लासभरितः नामज्जत् कूपारे न प्रापत् आपदं पर्वत शिखरपातनेपि न आविन्दत काञ्चिदपि बाधाम् आशीविषसहस्रदष्टः नापि अधिजगाम विकृतिलेशं दारुणतर गरल प्राशनोऽपि न अभवन् निशित शस्त्र प्रहार गोचरः न अभिभ्यत् त्रिलोकैक वीरात् क्रूराग्रेसरादपि पितुः किन्तु सुलभतयैव निस्तीर्य सकला अपि विपत्ततीः प्रत्यक्षीचकार कमला वल्लभं कमलासनादिसुर सत्तमं कमलाक्षं नरहरि रूपेण अवतीर्णं यदवज्ञाय वीरवरोऽपि हिरण्यकशिपुः खरतर नखर विदीर्णोदरो बभूव निरयादरः इति तत्र प्रह्लादोऽपि स्वशीलेनैव आपदां गणं समुत्तीर्य भगवद्दर्शनं प्राप्तवान्। वीरवरोऽपि हिरण्यकशिपुः शीलरहितः सन् तत्र ममार इति वर्णयन्ति। एवमेव यदासाद्य पंचवर्षदेशीयः सापत्न मातृ परुष वचो विदीर्ण हृदयः भगवता नारदेन उपदिष्टः गहनं वनं प्रविष्टः चीर्ण तीव्रव्रताः तीव्रतपाः भगवन्तं वासुदेवं प्रसाद्य जननी समेतो बुभुजे ध्रुवं नक्षत्रलोक साम्राज्यं यादवधीर्य हीनः दुरभिमानः विषयवासनाधीनः वसुधायाः इनोपि वेनो नाम तपो भासुर महीसुर हुंकार मात्रेणैव स्वीचकार परेत पति पुरातिथेयम् यमधिष्ठाय युधिष्ठिरादयः पाण्डवाः प्रथमं विविध विपज्जाल पतिता अपि भगवतः वासुदेव प्रसादेन अन्वभवन् मनोरथातिकः प्रमोद परंपरां परां कोटिम् अधिरूढाम् एवं कलियुगेऽपि ऐतिहासिकाः पुरुषाः यदुपाश्रित्यैव विमल यशः शरीरेण अद्यापि जीवन्ति इति तत्र शीलस्य महत्ताम् ऐतिहासिक घटनाः समुदाहृत्य वर्णयन्ति। अद्य तेषां दृष्टिगोचरं दृष्टिगोचरः शीलस्य दृष्टिगोचरं पतनं विषादेन वर्णयन्ति। महिलानाम शीलस्य जन्मभूमिः शीलवत्यः एव ललनाः जगत्पावनाः तायेव यदि शीलम् उल्लङ्घयेयुः तर्हि कं वा शरणम् उपगच्छेत् तत् प्रयत्न परिरक्षणीयं खलु शीलं निर्बन्ध सापेक्षं शिथिलिते च निर्बन्धे सच्चिद्रात् चर्मपात्रात् जलमिव गलति शीलं शीलभ्रष्टो हि समाजः तत्रापि स्त्री समाजः परेतकल्पः एव परास्त पावित्र्यः अतएव शीलरक्षणाय तन्मूलक पावित्र्याय च नैकविधान् निर्बन्धान् अकार्षुः सूक्ष्मदृशः समाजहितैकदृष्टयः प्राक्तन महर्षयः ये किल आधुनिकैः वैदेशिका विद्या मदिरास्वादन विलुप्त विवेकैः नवसुधारणा पिशाचिका ग्रस्तैः कामचारिता प्रतिबंधकतया व्यक्ति स्वातंत्र्य विघटकाः इति प्रलपद्भिः पदे पदे परिभ्रूयन्ते। तत्र विदेश विद्या मदिरास्वादन विलुप्त विवेकाः नवसुधारण पिशाचिका ग्रस्ताः कामचारिता प्रतिबंधकतया व्यक्ति स्वातंत्र्य विघटकाः इति प्रलपन्तः तस्मिन्नपि काले आसन् एतस्मिन्नपि काले वर्तन्ते। निर्बंध दूरीकरणमेव महापौरुषं मन्यते तथा उपदिश्यते। अपथे प्रवर्त्यते च स्वभावतः एव चपलवृत्तिः स्त्री जातिः एवं निरस्त निर्बंधे वनिता समाजे कथं नाम शीलं स्थलं लभेत शीलभ्रष्टासु कुलीनास्वपि ललनासु किं वा गौरवं देशस्य पारलौकिक भयम् आस्तां नाम दूरे इति तत्र स्त्रियः वेदिकासु सौन्दर्य
प्रदर्शन दीक्षिताः शील विषये विस्मरणशीलाः यथा तत्र अभिनयं कुर्वन्ति तद्विषये विषादेन एते शीलदेवते इति अनाथास इति लेखनम् एतत् प्रकटितवन्तः। तत्र वर्ण्यते अवयवाः इव कोमलाः खलु भावनाः भामिनीनां पुरुषापेक्षया इति सर्वसम्मतमिदम् ईषदिव दोषेण स्पृष्टास्ता हि अचिरादेव महतीं विकृतिम् आपत्स्यन्ते। सहवास दोषेण वा दुर्वाङ्मय अनुवासनेन वा अश्लीलमय नाटक वाचाट चित्रपट अवलोकनेन वा अवस्थान्तरम् आपद्यते योगिनोपि मनः किं पुनः कामिनी जीवनस्य किं पुनः स्वतो विविध मनोवृत्ति विलासि पुरुष भूयिष्ठायां रंगभूमौ नेपथ्यं बिभ्रतीनां निर्लज्जं विविधम् अभिनयन्तीनां नृत्यन्तीनां च भावनोद्रिक्त चेतसां सीमन्तिनीनाम् इति एते तु यदा अस्मिन् काले चलनचित्रादिकम् अपश्यन् तर्हि कीदृश भाषया स्वकीय व्यथाम् आवेदयन्ति स्म इति न जानीमः। तस्मिन् काले एतादृश कालवत् नातीव सौन्दर्य प्रदर्शनादिकम् आसीत्, परन्तु तस्मिन्नेव काले ते स्त्रीणां शील उपेक्षाम् एवं विषादेन तत्र लेखनं कुर्वन्ति, तत्र वर्तन्ते। अतएव सुधारणमये अस्मिन् समये न कोऽपि कमपि निर्बद्धुं प्रभवति। स्वच्छन्दं यत्किमपि कर्तुं स्वतन्त्राः एव सर्वे सर्वत्र सर्वदा। न जाति निर्बन्धः न वा नीति निर्बन्धः नापि रीति निर्बन्धः नो वा भीति निर्बन्धः। अतएव कुलीनाः प्रौढाः कन्यकाः अनंग विवश पुरुषान्तरंगे रंगस्थले गांगेय प्रभा हृदयंगमानि अंगानि उपदर्शयतीः विलासमयान् नर्तित भ्रूलतान् प्रणयोत्तरंगान् तरंग तरलतरान् अपांगान् दिक्षु किरतीः विकार गुरुणां शरदिन्दु विडिम्बिना मंदस्मितेन अमन्दानन्दं संदिशन्तीः कटिन्यस्तकरं कणत् कनक कंकणं रणन्मणि नूपुरं कोमल प्रपदाहत भूतलम अंतरा अंतरा सलीलम शिरश्चुबुकंच स्पर्शम स्पर्शम प्रसारितकरं वक्षस्थल विस्रस्त वसनांचलम विविध पद विक्षेपेण नृत्यतीः विवृत वदनं श्रृंगार रसश्राविणीं साधुजन कर्ण विवर अंगारायमाणां कामकुजन मंगलमयीं संगीत भंगीं अंगीकुर्वतीः कोमलांगीः विलोकयन् को वा न ब्रूयात् वेश्या जनम् इमाः अतिशेरते विलासमयैः दर्शित शीलाभावैः भावैः इति एतादृशं शीलभञ्जनं लज्जा निर्मूलनं च स्त्रीनटनं कुलीनस्त्रीनटनं राष्ट्रधुरीणं मन्यैः प्रोत्साह्यते दशमीं दशाम् आपन्नेनापि महात्मना अनुमोद्यते इत्यहो दौर्भाग्यस्य परमसीमा भारभुवः अहो अविवेक साम्राज्यस्य दुरन्ता प्रभविष्णुता इति एते तत्र इदानीं तदानीं श्रीनिवासाचार्याणां काले तत्र मोबाइल यन्त्रं नागतं जंगमवाणी नैव आगता एतेषा परन्तु तस्मिन्नेव काले यदा पुरुषाः गृहात् बहिर्निर्गत्य तत्र नाटकादिषु पात्रं प्रेक्षक पात्रं वहन्ति तदानीं तत्र तादृश स्त्रीणां नर्तन चातुर्यं सौन्दर्य प्रदर्शनादिकं विश्रुत्य ते विषादेन शीलस्य अधपतनं मा भूत् इति सर्वान् जागरयन्ति स्म। इदानीं तत्र करतलामलकः भवति इतिवत् करतले एव सर्वविध शीलभ्रंशक चित्रदर्शनं बालकानां यूनां च हस्ते विराजते। एते कालस्य व्यत्यासेपि शीलस्य पातव्यत्यासः नैव इति वयम् अत्र विषादेन वच्मः। अनन्तरं अन्या लेखना अस्ति तेषां शास्त्रीयाणि लेखनान्यपि अत्र वेदांत संबंधीनि तथा न्यायमत संबंधीनि मीमांसकमत संबंधीनि च लेखनानि अत्र विस्तारेण वर्तन्ते। अनन्तरं सुभाष चंद्र बोस तेषां निर्गमनं कथमिति इदानीमपि
ग्रस्तमस्ति तद्विषये ते वर्णयन्ति तेषां लेखनमेव अहं पठामि। तत्र चन्द्रग्रहणविषये अशुभा वार्ता इति तत्र शिरो नाम दत्वा विस्तृते लेखने एकः भागः। तत्र ततः सुभाषचन्द्रः जर्मन देशे ड्रेस्डेन् इत्यत्र आजाद हिंदू सेनां प्रत्यष्ठापयत्। पूर्व एशियास्थ भारतीयानां नेतृत्वम् उररीकर्तुं सुभाषः बर्लिन् नगरात् जलमग्नयानेन जपान् देशम् आगन्तुं निरगात्। अनन्तरं 43-19 जून वत्सरे जून मासे टोकियो नगरम् आगच्छत्। 4 जुलै दिवसे सिंगपूर नगरे प्रकाश सभायां श्रीमान् सुभाष चंद्र महोदयः आजाद हिंदू सर्वकारं प्रतिष्ठापितवान्। तथैव 5मे दिने जुलै मासे सिंगापुरे समुपस्थितान् आजाद सैनिकान् उद्दिश्य चलतु देहलीम् इति ध्येयवाक्यम् आवेदयन्। ततः सर्वे आजाद सैनिकाः चलो दिल्ली इत्येवम् आघोषेन्। दिनांके तारके 26 आगस्ट मध्ये सुभाष चंद्र बोस महोदयः आजाद सैनिकानां प्रत्यक्षतः नेतृत्वम् अंगीकृत्य नेताजी पद अलंकृतो अभूत्। 21 अक्टोबर दिवसे आजाद हिंदू सर्वकारः सुव्यवस्था पुरस्सरं प्रतिष्ठापितः। तत्र स्वतंत्र भारत व्यवस्थां गान्धीतः पूर्वम् एते प्रतिष्ठापितवन्तः इति अत्र उल्लेखः क्रियते। अनन्तरं 25 दिनाङ्के ब्रिटन अमेरिकाभ्यां सह विरुद्धं युद्धारम्भम् उद्घोषितवान्। 43-19 वत्सरे क्रैस्तवर्षे डिसेम्बर् मासे नेता सुभाषचन्द्रः पोर्ट ब्लेयर इत्यत्र स्वकीयं त्रिवर्णध्वजम् उदभासयत्। तस्मिन्नेव अब्दे श्रीमती सुभाष जननी प्रभावती देवी दिवंगता। मे मासे जून मासे च नेतृप्रवरः सुभाषः स्वतंत्र भारत बालसेनामपि आस्थापयन्। एतस्मिन्नेव मासे भारतीय निधिं स्थापितवान्। एवमादिकम् उक्त्वा ನೆನ್ಪಿಟ್ಕೊಂಡೆಲ್ಲ ಅವನ ಪ್ರಣವನ ಹತ್ರ ಕೇಳ್ತಾನೆ. ಇವತ್ತು ಕೇಳ್ದೆ ಅಂದೆ ಎಲ್ಲಿ ಕೇಳ್ಬೇಡ್ವಾ ಆಗಸ್ಟ್ ದಿನೇ वीरस्वर्गम् दुःखदायिनी टोकियो रेडियो द्वारा अखिल जगतः श्रुति विवरम् अपूरयत्। असत्यमिदं वृत्तं स जीवतीति केचन प्रत्यायकैः उपायैः आवेदयन्ति। केचन मृतः इति निरूपयन्ति। परम् अखिले भारतेऽपि सर्वे जनाः प्रयाणवार्ता विदथा एव भवता इत्यभिलषन्ति इत्यलम् इति 1919 अक्टोबर मासे केसरी पत्रिकायां प्रकटितः प्रकटितात् केसरीतः सन्निहितः इति तेषां कृतज्ञतां स्मरामः इति उल्लेखयन्। तत्र यस्मिन् दिने सुभाषचन्द्र महोदयस्य निर्याण वार्ता श्रुता तस्मिन् समये लिखितः अयं लेखः इति अत्र वर्ण्यते। ಆಯ್ತು ಬೇಡ ಅಲ್ಲ ನಾನೇ ಹೋಗ್ತೀನಿ तस्मिन्नपि काले ಆಯ್ತು ಅಂತೂ ಒಂದೆರಡು ದಿವಸ ಸುಮ್ಮನೆ मृतो वा न मृतो वा इति विवादः एतस्मिन्नपि काले श्रूयते। तस्मिन्नपि काले आसीत् इति अनेन लेखनेन अस्माकं विवृतः भवति। अत्र एवम् अन्यमपि लेखनमस्ति। सुभाषचन्द्रस्य बर्लिन् प्रयाणविषयिक अद्भुतकथा। स्वतन्त्र भारतस्य प्रथमतः सेनापति नेतृवरः श्री सुभाषचन्द्र बोस् महोदयः जपान देशे विमान अपघातेन सत्यमेव स्वर्गम् अगात् उत न इति विषयः नाद्यापि निश्चयेन अधिगन्तुं शक्यते। गूढोऽयं विषयः। तत्सम्बन्धेन विविधाः वार्ताः उद्भवदिनादारभ्य अद्य यावत् प्रसृता नवनवा इव जनश्रुतिगोचरा भवन्त्येव। समालोचने क्रियमाणे महान् ग्रन्थः एव भवेत्।
तास्ता वार्ताः नेत्रप्रवर सान्निध्य जुषानां सकाश उपलब्धाः प्रकाशिताः इत्येतत् कारणेन विश्वसनीया एव इति विचार स्वाभाविकः प्रतीति विषयो भवति। परं तासु परस्परं विरुद्धासु विमर्श विषयताम् आपादितासु संशयः उत्पद्यते इति तत्र लेखः तेषां जीवने अन्तिमसमये कश्चन रोगः तान् अबाधत्। तस्मिन् समये एतेषां परमं तत्र श्रीनिवासाचार्याणां चरमं पत्रम् इति एकमस्ति। हृदयविद्रावकः विशेषेण विषादावहः अयं विषयः। ते रुग्णाः त्रिदिनेषु मृतो भविष्यामि इति जानन्तः स्वकीय जीवनस्य विषये न कञ्चिदपि विषादं प्रकटितवन्तः। किन्तु मम मरणोत्तरे मधुरवाणी पत्रिका कथम् उज्जीविता भवेत् इत्येव तत्र सन्देशं लिखन्ति। तेषां कानिचन वाक्यानि तेषाम् अन्तिमपत्रतः वदामि। सहसम्पादकानां सविधे प्रणयपूर्वकाः प्रणिपाताः इदानीं अत्र यदा यूयम् आगताः तदैव मम द्वितीयानपि वेगात् वर्धिष्णुः आसीत् यकृद्रोगः। इदानीं भूमिं गतः यकृद्विकारः उदररोगात्मनां असाध्यः एव सिद्धिः। यद्यपि वैद्यवर्याः तथा स्पष्टं नैराश्य उद्गारं नैव आविष्कुर्वन्ति, परम् अनेकशः बहुनम् अन्यत्र एतत् रोगस्य दुष्परिणामं दृष्टवतः तानि सर्वाण्यपि दुर्लक्षणानि मयि पश्यतः अथवा अनुभवतः मम निश्चये एव जातो वर्तते यदस्मात् रोगान् नाहम् उन्मुक्तो भवेयम् इति। इदं कटुकमपि सत्यं यदचिरात् मासाभ्यन्तरे एव मया भूलोकयात्रा समापनीया। इदानीं मम जीवननाटकस्य चरमः अङ्कः अयम्। दिने दिने शक्तिः क्षीणा भवति। प्रायः एतदेव अन्तिमपत्रं भवेत्। इतः परं लेखनीम् उद्धर्तुं नाहं शक्नोमि। अधुना तु एतत् पत्रं मया कियता प्रयासेन लिखितम् इत्येतत् अक्षरैरेव अनुमातुं शक्यते। वस्तुतः मम मरणे न किमपि शोचनीयं वर्तते। अहमिदानीं कृतकृत्यः एव। मम उभावपि पुत्रौ संसारनिर्वहणपर्याप्तं वेतनं सम्पादयतः। कान्ता तु बहोकालात् प्रागेव कुङ्कुमाङ्कितालिकान्ता भूत्वा भर्तुर्मम पुरतः एव परेतपतिपालितपुरी पान्था अभूत्। मयापि आयुषः बहुभागः पुराण पाठ प्रवचन पारायण पूजा जप तपो व्रतादिभिः अनुष्ठानादिभिरेव व्यतीतः इति। परलोकेऽपि न मम आत्यन्तिकं दुःखमिति एवमहम् इदानीं निश्चिन्तोऽस्मि। मम आयुष्य विहितं महाकार्यं नाम मधुरवाणी प्रकाशनमेव। विद्यन्ते विद्योतन्ते च वसुन्धरावलये भूयांसः विद्वांसः। परं न केनापि संस्कृतपत्रिकां चिरं प्रकाशयितुम् अपारि। अस्माभिस्तु 12 वर्षाणि यावन् निरन्तरायञ्च मधुरवाणी प्रचलिता इति अभिमानेन स्फार्यते हृदयं। स्वयमेव स्वतन्त्रमेव आस्फालयितुं सोत्साहं विद्यन्ते भक्तः। एतादृश मुमूर्षावस्थायामपि मधुरवाण्या अङ्का यदि दृश्यन्ते तदा आनन्देन स्थिमितमेव भवति हृदयम्। उल्लासेन अन्तरङ्गं सर्वापि च रोगवेदना सम्पूर्णमेव विस्मृता भवति। मम आशा तेषां पत्रिकाविषये यादृशी आशा आसीत् इति वर्णयन्ति। मम आशा आसीत् यदीयं वाणी साप्ताहिकी क्रमशः दैनिकी अपि कर्तव्या इति। परं विधाता मम आयुर्मानं यत् परिमितमेव निरदिशत्। मम तु चिरादेका आकाङ्क्षा आसीत्, अस्ति च अद्यापि जागरूकैव, यत् समग्रेऽपि भरतखण्डे एतादृशं एकमपि अन्विष्यापि नैव उपलभ्येत यत्र मधुरवाणी प्रवेशो नास्ति। एते मनोरथाः मया जन्मनि सिद्धिपदम् आरोपयितुं नैव शक्यन्ते इति विषादेन वर्णयन्ति। तत्र अनन्तरम् एते अस्याः पत्रिकायाः भविष्यं किं कर्तव्यम् इति विषये ते तत्र सूचनां ददाति। मम मते अद्य 12 वर्षदेशीयायाः
ಸೈನ್ಸ್ ಮ್ಯಾಥ್ಸ್ अतएव ಪಾಠ ಮಾಡ್ತಾರೆ उपवरायाः वाण्याः कविप्रवरः वरो ಮಾಡ್ತಾ वरो ಇದ್ದಾರೆ नाम भवानेव ಶಾಸ್ತ್ರ तद्रूपानुरूपः ಓದೋದಕ್ಕಿಂತ ಭಾರಿ गुणानुगुणः योग्यतमः ಅಂದ್ರೆ ಇವ್ರ ಥಿಂಕಿಂಗ್ ತುಂಬಾ जामाता च ಚೆನ್ನಾಗಿದೆ त्वं वरः श्रेष्ठः यद्येनां ತರ್ಕದ परिगृह्णासि ಪ್ರಭಾವ अन्विन्नासि चेत् ವ್ಯಾಕರಣದ ಪ್ರಭಾವದಿಂದ तदहमद्य रत्नं ಪ್ರತಿಯೊಂದಕ್ಕೂ समागच्छति काञ्चनेन इति ಒಂದು मनस्येव समाधदत् शकुन्तलां प्रतिगृहं प्रेष्य कण्वः इव तामद्य ಆ सम्प्रेष्य ನಿಟ್ಟಿನಲ್ಲಿ परिगृहीतो ಇವರೆಲ್ಲ तवान्तिकं प्रत्यर्पितं न्यास इव प्रकाम प्रकामविशदन्तरात्मा भवितुमिच्छामि इति ते अत्र प्रतिपादयन्ति ಜ್ಞಾನ अनन्तरं ಇಟ್ಕೊಂಡು ಏನ್ ಅದಕ್ಕಿಂತ ಯೋಚನೆ ಮಾಡ್ಲಿಕ್ಕೆ ಯಾಕೆ ನಿಮ್ಗೆ ಬರ್ತಾ ಇಲ್ಲ ಅಂತ ಅವ್ರು उपरि वदन्ति अहम् आशासे एतद् भारं त्वयि संस्थाप्य तस्यामहं त्वयि च सम्प्रति वीतचिन्तः सकलपत्रभार स्थापितो वत्समूर्ध्नि ಮಗನೇ ಬರ್ತಾ ಇಲ್ಲಲ್ಲ ಅಂತ ಅವ್ರಿಗೆ ಅಷ್ಟೇ भारं त्वयि संस्थाप्य ಸ್ವಲ್ಪ तस्यामहं त्वयि च सम्प्रति वीतचिन्तः अहमाशासे यदचिरादेव ಅವರು इयं ಸಂಪೂರ್ಣ कोट्यधिक ನಾನು भारतीय ಜವಾಬ್ದಾರಿ ಕೊಡಿ ಅಂತ कुटीरेषु ಹೇಳಿದ್ದಾರೆ पर्यटन्ति कटु ಸೈನ್ಸ್ विमर्श ಮ್ಯಾಥ್ಸ್ ಇಂಗ್ಲಿಷ್ पटूनामपि मदन पुटी नटी भावमापन्ना अत्युत्तम देवभाषा ಮಕ್ಕಳಿಗೆ पत्रिकाणां ಜ್ಞಾನ उच्चतमां ಇರುತ್ತೆ कोटिं ಕಾನ್ಫಿಡೆನ್ಸ್ ಇರಲ್ಲ साटोपपाटीकमाना ನಾವು ಕಲ್ತಿದ್ರ सर्वशाला ಮಹತ್ವ ತಮಗೆ कालेजन ಗೊತ್ತಿರಲ್ಲ चटुला वटु पटाली पठन ಇದು पाठन ಆಗ್ಬಾರ್ದು पाटी प्रविष्टा ಇಷ್ಟೆಲ್ಲ ಕಲ್ತ್ಕೊಂಡು विधिवधूटी साहित्य वाटी चाटु पटु चेटी भूत्वा सर्वेषामपि रसिकानां गृहिणी सचिवः मिथः सखी गुरुः एवं ललिते कलाविधौ भवेदाचन्द्रतारकं संस्कृत साहित्य गगनांगणे ध्रुवतारका भूत्वा प्रकाशेत् प्रचलेत् प्रसरेत् प्रचरेत् प्रसिद्धेत् प्रीणयेत् प्रगच्छेत् च इति तत्र मरणशय्यायां ते शयनं कृताः एवं पत्रिकायाः विषये आशां तत्र प्रदर्शयन्ति ಇದರಲ್ಲಿ ತುಂಬಾ ದೊಡ್ಡ सम्पादकाः रामाचार्याः वर्तन्ते तव सर्वविध साहाय्यार्थे सर्वविध साहाय्यार्थी आश्वासनं दीयन्ते ಕಾನ್ಫಿಡೆಂಟ್ ಹಿಂಗೆ ಮಾಡ್ಬೇಕು ಹಿಂಗೆ ಮಾಡ್ಬೇಕು आषाढादपि पीयूषं स्पन्दते तत्र ಅಲ್ಲಿ आचार्याणां सहकारेण ಅಲ್ಲಿ ಪ್ರಿಪೇರ್ ಅಲ್ಲ कीदृश भाषणं भवेत् तत्र विषये ते वदन्ति एवं मुद्राराक्षस कार्यभारः परं त्वया वोढव्यः अन्यत् सर्वमपि रामनाम प्रभावात् निरातङ्कं प्रचलति पाषाणादपि पीयूषं स्पन्दते यत्प्रभावतः शब्दाब्धि लब्धवैदग्ध्ये रामे रक्षति काक्षतिः इति धैर्ये ध्येयमादाय कार्ये प्रवर्तस्व तेषां सर्वाधिकारित्वे न किमपि परिहीयते इति तत्र स्वकीय अनेन पत्रेण प्रकटयन्ति ಎಷ್ಟು ಅದ್ಭುತ ಸೈನ್ಸ್ ಇರುತ್ತೆ अयम् अस्माकं जीवनसन्देशः तस्मात् साधु विचिन्त्य साहसधनान् उच्चैश्च कृत्यं महत् अस्यां बाल्यत एव वर्धितवतीं ಆ ತರ ಮಾಡ್ಬೇಕು ಅವ್ರದ್ದು चिन्तते ಲರ್ನಿಂಗ್ सामान्य ಮ್ಯಾನೇಜ್ಮೆಂಟ್ प्रतिपत्ति ಅಂತಿದೆ योग्य सुरसा ಅದು पत्रेषु ಪ್ರತಿಯೊಂದಕ್ಕೂ कार्यात्मया ಒಂದೊಂದು ಚಾಪ್ಟರ್ ತಗೊಂಡ್ರು अध्यायत्वमतः परं न खलु ಈ तत् ಪಾಠ वाच्यं ಯಾಕೆ पुरा ಮಾಡ್ತಾ ಇದ್ವಿ चालकैः ಅದ್ರ ಉದ್ದೇಶ ಏನು ಮಕ್ಕಳ ಬುದ್ಧಿಮಟ್ಟ ಎಲ್ಲಿ ಅದನ್ನ ಮಾಡಿ ಅದನ್ನೆಲ್ಲ ಅವರು ಪ್ರಮಾಣೀಕರಿಸ್ತಾರೆ ಅದು रूपान्तरीकृत्य एते वर्णयन्ति अनन्तरं तेषां भावना अतीव जन्मान्तरे यद्यहं देवदेव अहम् एतदेव प्रार्थये यत् स्वामिन् मां पुनर्जन्मवाणी वाचकं कारय यदि नमः तादृशं भाग्यं तर्हि कमपि पत्रप्रापकं पोस्ट्मन् कारय येन शतशो मधुरवाणी संचिका सौभाग्यं जडं कर्तुं तव आकांक्षा तदा मधुरवाणी निक्षेपण मञ्जूषामेव एवञ्च यत्किमपि वा भवतु मधुरवाणी वियोगस्तु जन्म जन्मान्तरेऽपि मा भूदिति जन्मान्तरे यद्यहं पशुर्वा पक्षी वा भूत्वा कस्यचित् गृहे बद्धो भविष्यामि तदापि तत्र मधुरवाण्यङ्कम् अवलोकयिष्यामि वा तदापि मम आनन्दानन्द सिन्धुरुत्तरङ्गः एव भवेत् अतो मम मुमूर्षावस्थाम् आपन्यस्य इयम् एकाकाङ्क्षा युष्माभिः परिपूर्णीया यन्मधुरवाणी मदनन्तरं प्रतिबद्धा मा भूदिति मम मननानन्तरमपि मदर्थे शोकः नैव कर्तव्यः यतो हि एकान्त विध्वंसिषु मद्विधानां पिण्डेषु अनास्था खलु भौतिकेषु यदि ममोपरि सत्यमेव युष्माकं प्रेम स्नेहो वर्तेत तर्हि इयमेव मदीया प्रार्थना यत् यशश्शरीरे भव मे दयालुः इति चरमः प्रणामाञ्जलिः इति श्रीनिवासाचार्याणां तत्र हृदये संस्कृतस्य विषये यादृशी घनीभूता भावना वर्तते संस्कृत प्रचारः संस्कृति प्रचारश्च तेषां
तत्र कीदृशी दीक्षा आसीत् इति सर्वोऽपि विचारः अनेन पत्रेण अस्माभिः ज्ञातुं शक्यते। तादृश बुर्ली श्रीनिवासाचार्याः स्वातन्त्र्यपूर्वकाले 12 वर्षपर्यन्तं मधुरवाणी पत्रिकां तत्र प्रारभ्य संस्कृतप्रचारं कृतवन्तः। शास्त्राभ्यासं शास्त्रपाठप्रवचनमपि कृतवन्तः। तेषां नैव धनादिकमासीत्, दारिद्र्यमेव सम्पत् तदेव। तादृश धनाकाङ्क्षां विनैव केवलं संस्कृत शास्त्र प्रेम्णा एव एवं ते अवर्तन्त इति अस्माकं स्फूर्तिप्रदम् एतेषां चरितमिति संवर्ण्य अस्मात् प्रवचनात् अहं विरमामि। एतेषां स्मरणे अवकाशः प्रदत्तः संशोधनमन्दिरतः इति तत्र पूर्णप्रज्ञसंशोधनमन्दिर निदेशकानां कृते अहं कार्तज्ञं व्याहरामि। हरये नमः। श्रीकृष्णार्पणमस्तु। हरये नमः। एतावता कालेन वाक्प्रसूनैः सन्तोषितवत्यः बुर्ली श्रीनिवासाचार्याणां विषये सूचनं दत्तवद्भ्यः रामविठलाचार्येभ्यः भूयांसि नमांसि। आचार्यैः अनेके विषयाः निरूपिताः महात्मनां विषये। ब्रिटिश् सर्वकारस्य समये पत्रिकाचालनं तादृशं सुलभं नासीत्। तदानीं 12 वर्षपर्यन्तं ते मधुरवाणी